माहेश्वराणि सूत्राणि अथ अष्टाध्यायी सूत्र पाठः षष्ठो अध्यायः चतुर्थः पादः कीर्तन अस्ति वा न महोदय अहम् अस्मि महोदय कल्याणी कल्याणी भवति एव अङ्गस्य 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 हलः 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 नामी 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 न तिसृ च तसृ न तिसृ च तसृ न तिसृ च तसृ छन्दस्युभयथा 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 ऋच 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 नोपधायाः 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 सर्वनामस्थाने चासं बुद्धौ सर्वनामस्थाने चासं बुद्धौ सर्वनामस्थाने चासं बुद्धौ वाशपूर्वस्य निगमे वाशपूर्वस्य निगमे वाशपूर्वस्य निगमे शान्तमहतः संयोगस्य शान्तमहतः संयोगस्य शान्तमहतः संयोगस्य अत्रिन्त्रिस्वसृनपृनेष्टृत्वष्टृक्षत्रिहोत्रपौत्रप्रशास्त्रीणाम् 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 इन्हन् पूषायार् पूषायार्न यार्मणां क्षौ इन्हन् पूषा इन्हन् पूषायार्म अर् पूष अर्यम्नां सो पूषायार्यम्नां क्षौ इन्हन् पूषायार्यम्नां क्षौ इन्हन् पूषार्यं नाम शौ इन्हन् पूषार्यं नाम शौ सौच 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 अत्वसन्तस्य च अत्वसन्तस्य च धातोः अत्वसन्तस्य च धातोः अत्वसन्तस्य च धातोः अनुनासिकस्य क्विजलोः किति अनुनासिकस्य क्विजलोः निति अनुनासिकस्य क्विजलोः निति अज्जनगमांसनि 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 तनोतेर्विभाषा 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 क्रमश्चक्त्वि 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 च्वोषूडनुनासिके च च्वोषूडननुनासिके च च्वोषूडननुनासिके च ज्वरत्रवश्रिव्यविमवामुपधायाश्च ज्वरत्वरश्रिव्यविमवामुपधायाश्च ज्वरत्वरश्रिव्यविमवामुपधायाश्च राल्लोपः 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 असिद्धवदत्राभात् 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 स्नान्नलोपः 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 अनिदितां हल उपधायाहिति अनिदितां हल उपधायाहिति अनिदितां हल उपधायाहिति दंशसंजस्वञ्जांशपि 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 रञ्जेश्च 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 घञ्च भावकरणयोः घञ्च भावकरणयोः घञ्च भावकरणयोः स्यदोजवे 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 अवोदैधौ तद्मप्रश्रथहिमश्रथाः अवोदैधौद्मप्रश्रथहिमश्रथाः अवोदैधौद्मप्रश्रथहिमश्रथाः काञ्चेः पूजायाम्
नांचेस पूजायाम नांचेस पूजायाम त्रिस्कन्दिस्यन्दोः पृथ्वीस्कन्दिस्यन्दोः पृथ्वीस्कन्दिस्यन्दोः जान्तनशां विभाषा जान्तनशां विभाषा जान्तनशां विभाषा भञ्जेश्च चिनि भञ्जेश्च चिणि भञ्जेश्च चिणि शास इदं हलोः शास इदं हलोः शास इदं हलोः शाहौ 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 हन्तेर्जः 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 अनुदात्तोपदेशवनतितनोत्यादीनामनुनासिकलोपोज्झलिकिति अनुदात्तोपदेशवनतितनोत्यादीनाम् अनुनासिकलोपोज्झलिग्निति अनुदात्तोपदेशवनतितनोत्यादीनाम् अनुनासिकलोपोज्झलिग्निति वाल्यपि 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 नक्तिचिदीर्घश्च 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 गमः क्वौ गमः क्वौ गमः क्वौ विद्वनोरनुनासिकस्यात् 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 धन्यवादः धन्यवादः।